संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां स्वागतम्। संस्कृतेन कथं परिचयः प्राप्तव्यः इति भवन्तः सर्वे पूर्वतनपाठे एव ज्ञातवन्तः। अद्य अन्येन क्रमेण अपि परिचयस्य अन्येषामपि अभ्यासं वयं कुर्मः। अहं विश्वासः। अहं विश्वासः। भवान् कः? अहं सुधीरः। अहं विश्वासः। भवान् कः? अहं मंजुनाथः। भवान् कः? अहम् उदयनः। उत्तमम्। अहं विश्वासः। भवती का? अहं नर्तकी। ओ भवती नर्तकी। उत्तमम् उत्तमम्। अहम् अभिनेत्री। भवती का? अहम् अभिनेत्री। अहं भवान् भवती। अहं विश्वासः। अहं शिक्षकः। अहं शिक्षकः। भवान् कः? अहं छात्रः। भवान् कः? अहं छात्रः। भवान् कः? अहम् अधिवक्ता। अधिवक्ता। अहं शिक्षकः। भवती का? अहं छात्रा। भवती का? अहं तन्त्रज्ञा। अहं गृहिणी। भवती का? अहं शिक्षकी। शिक्षिका। अहं शिक्षिका। वदतु भवती का? अहं शिक्षिका। उत्तमम्। भवान् कः? अहं तन्त्रज्ञ। भवान् कः? अहं सैनिकः। भवान् कः? अहं युवकः। मम नाम अहम्। एतद् वाक्यद्वयं योजयित्वा वयं परिचयं वदामः। अतीव सुखेन परिचयं वदामः। यथा मम नाम विश्वासः। अहं शिक्षकः। एतेन क्रमेण भवन्तः वदन्तु। भवान् वदतु। मम नाम सुधीरः। अहं छात्रः। भवान् वदतु। मम नाम दिनकरः। अहम् अधिवक्ता। उत्तमम्। मम नाम इन्दुशेखरः। अहं तन्त्रज्ञः। मम नाम महादेवी। अहं शिक्षिका। उत्तमम्। मम नाम पंकजा। अहं गृहिणी। मम नाम राजलक्ष्मी। अहं नर्तकी। मम नाम गीता। अहम् अभिनेत्री। उत्तमम्। अब तक आपको इन शब्दों का अर्थ तथा प्रयोग का ज्ञान हो चुका होगा। पुरुषों के लिए आदर सूचक आप के लिए भवान का प्रयोग करते हैं तथा महिलाओं के लिए भवती का प्रयोग। सामान्यतः परिचय के समय मम नाम सरगम अहम अभिनेत्री ऐसा बोलते हैं। इसी प्रकार के कुछ उदाहरण और देखिएगा। मम नाम हेमा पंचमुखी। अहम अभिनेत्री। मम नाम कुसुमा। अहम गायिका। मम नाम शिल्पा। अहं वैद्या। मम नाम विदिशा। अहं छात्रा। मम नाम विदिता। अहं बालिका। मम नाम गोपालः। अहं कृषिकः। मम नाम गंगारामः। अहं कर्मकरः। मम नाम वासुदेवः। अहं पाचकः। अर्थात हम इन दोनों वाक्यों को मिलाकर प्रयोग करेंगे। अब आप भी इन वाक्यों का प्रयोग कर परस्पर परिचय प्राप्त करें। सः उदयनः। सः छात्रः। सः छात्रः वा? आम् सः छात्रः। तत् कृष्णफलकं वा? सा सरस्वती वा? किसी भी वाक्य के अंत में वा जोड़ने से वह वाक्य प्रश्नात्मक बन जाता है। जैसे सह शिक्षकः। अब इसी वाक्य के अंत में अगर वा जोड़ दिया जाए तो यह प्रश्नात्मक वाक्य बन जाएगा। जैसे सह शिक्षकः वा? सा गृहिणी वा? सा तंत्रज्ञा वा? सा
अभिनेत्री वा? जब उत्तर स्वीकारात्मक हो तब हम आम कहेंगे, जैसे सा तंत्रज्ञा वा? सा अभिनेत्री वा? आम सा गृहिणी, आम सा अभिनेत्री, आम सा तंत्रज्ञा। सः दिनकरः, सः वैद्यः वा? न, सः वैद्यः न। सः छात्रः वा? उत्तर जब अस्वीकारात्मक हो तो हम न शब्द का प्रयोग करेंगे, जैसे सः छात्रः वा? न सः वैद्यः न, न सः छात्रः न, न एतत् पुस्तकं न। एतत् फलं वा? एतत् फेनकं वा? एतत् उपनेत्रं वा? एतत् पुस्तकं वा? कंकतम्। उत्तमम्। श्रेयसः छात्रः वा? दिनकरः अधिवक्ता वा? चंद्रिका अभिनेत्री वा? इंदुशेखरः दुष्टः वा? प्रशान्तः सज्जनः वा? आम् आम्, प्रशान्तः सज्जनः। संस्कृतं सरलं वा? संस्कृतं मधुरं वा? सत्यं, संस्कृतं मधुरम्। इदानीम् अहं वदामि, भवन्तः अपि अभिनयं कुर्वन्तु। आम् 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 आम्, न न न न। उत्तिष्ठतु। तस्य नाम उदयनः, तस्य नाम उदयनः। तस्य नाम किम्? तस्य नाम श्रेयसः। तस्य नाम किम्? तस्य नाम इंदुशेखरः। कस्य नाम इंदुशेखरः? कस्य नाम इंदुशेखरः? कस्य नाम प्रशान्तः? उत्तिष्ठतु। तस्याः नाम राजेश्वरी। तस्याः नाम किम्? उत्तिष्ठतु। तस्याः नाम चंद्रिका। तस्याः नाम किम्? कस्याः नाम चंद्रिका? तस्याः नाम श्रीलक्ष्मीः। तस्याः नाम किम्? कस्याः नाम श्रीलक्ष्मीः? उत्तमम्। तस्य नाम इंदुशेखरः। एतस्य नाम सुधीरः। तस्य नाम इंदुशेखरः, एतस्य नाम सुधीरः। एतस्य नाम इंदुशेखरः, तस्य नाम सुधीरः। एतस्य नाम किम्? एतस्य नाम सुधीरः। एतस्य नाम किम्? एतस्य नाम मञ्जुनाथः। तस्य नाम किम्? एतस्य नाम शशिधरः।
तस्याः नाम शान्तला, तस्याः नाम शान्तला, एतस्याः नाम राजलक्ष्मीः, एतस्याः नाम शान्तला, तस्याः नाम राजलक्ष्मीः, तस्याः नाम राजलक्ष्मीः, एतस्याः नाम किम्? एतस्याः नाम राजलक्ष्मीः। एतस्याः नाम किम्? एतस्याः नाम गीता। तस्याः नाम किम्? एतस्याः नाम पंकजा। तस्याः नाम किम्? एतस्याः नाम महादेवी। समीप में विद्यमान व्यक्ति या वस्तु के बारे में कुछ कहेंगे तब एतस्य शब्द का प्रयोग करेंगे। दूर में विद्यमान व्यक्ति या वस्तु के बारे में कुछ कहेंगे तब तस्य शब्द का प्रयोग करेंगे। इसी प्रकार समीप में विद्यमान महिला के लिए एतस्याः और दूर में विद्यमान महिला के लिए तस्याः शब्द का प्रयोग करेंगे। जैसे एतस्य नाम सुधीरः, तस्य नाम इंदुशेखरः, एतस्याः नाम गीता, तस्याः नाम शान्तला। घटी, घटी, सुधीरस्य घटी, कस्य घटी? सुधीरस्य घटी। कस्य घटी? सुधीरस्य घटी। मुखम, कस्य मुखम? सुधीरस्य मुखम। कस्य मुखम? सुधीरस्य मुखम। उपनेत्रम, कस्य उपनेत्रम? सुधीरस्य उपनेत्रम। कस्य नासिका? सुधीरस्य नासिका। कस्य कर्णः? सुधीरस्य कर्णः। सुधीरस्य कर्णः। राम, कृष्ण, बालक, पुस्तक, गृह आदि अकारांत शब्द है। इनका षष्ठी विभक्ति में रामस्य, कृष्णस्य रूप बन जाता है। शब्द के अंत में स्य जोड़ने से सही रूप बन जाता है। घटी, घटी, गीतायाः घटी, कस्याः घटी? गीतायाः घटी। कस्याः घटी? गीतायाः घटी। कस्याः कंकणम्? गीतायाः कंकणम्। स्यूतः, पंकजायाः स्यूतः, कस्याः स्यूतः? पंकजायाः स्यूतः। करवस्त्रम्, कस्याः करवस्त्रम्? प्रियायाः करवस्त्रम्। उत्तिष्ठतु, ददातु। कुञ्चिका, कुञ्चिका, शान्तलायाः कुञ्चिका, कस्याः कुञ्चिका? शान्तलायाः कुञ्चिका। कस्याः कुञ्चिका? शान्तलायाः कुञ्चिका। सीता, लता, अनीता इत्यादि आकारांत स्त्रीलिंग शब्द हैं। इनका रूप सीतायाः, लतायाः बन जाता है। शब्द के अंत में याह जोड़ने पर इनका सही रूप बन सकता है। सा देवी, देवी, देव्याः नाम सरस्वती, देव्याः नाम किम्? देव्याः नाम सरस्वती। एषा नर्तकी। आभूषणम्, आभूषणम्, कस्याः आभूषणम्? नर्तक्याः आभूषणम्। कस्याः आभूषणम्? नर्तक्याः आभूषणम्। गृहिणी, सा गृहिणी। कंठहारः, कस्याः कंठहारः? गृहिण्याः कंठहारः। कस्याः कंठहारः? गृहिण्याः कंठहारः। उत्तमम्। इसी प्रकार पार्वती, नलिनी, नदी इत्यादि ईकारांत स्त्रीलिंग शब्द हैं। इनका रूप पार्वत्याः, नलिन्याः इत्यादि में बन सकता है। पुस्तकम, पुस्तकस्य नाम श्रीमद्भगवद्गीता। पुस्तकस्य नाम किम्? पुस्तकस्य नाम श्रीमद्भगवद्गीता। काव्यम, काव्यस्य नाम श्रीभार्गवराघवीयम्। काव्यस्य नाम किम्? काव्यस्य नाम श्रीभार्गवराघवीयम्।
अस्माकं देशस्य नाम किम्? अस्माकं देशस्य नाम भारतम्। देशस्य नाम किम्? देशस्य नाम भारतम्। शिक्षकस्य नाम किम्? शिक्षकस्य नाम विश्वासः। साधु साधु। उदयनः उदयनस्य, सुधीरः सुधीरस्य, गीता गीतायाः, प्रिया प्रियायाः, राजेश्वरी राजेश्वर्याः, श्रीलक्ष्मी श्रीलक्ष्म्याः एवं रूपाणि भवन्ति। वयम् इदानीम् एकम् अभ्यासं कुर्मः। रामः अस्ति, सर्वे रामस्य वदन्ति। रामः कृष्णः कृष्णस्य, प्रमोदस्य, बाबुलालस्य, रामानन्दस्य, रामचरणस्य, राधेश्यामस्य, शिक्षकस्य, लेखकस्य, छात्रस्य, पुस्तकस्य, फलस्य, पुष्पस्य, मन्दिरस्य, नगरस्य, सीतायाः, सीतायाः वदन्तु। सीतायाः, राधायाः, अनितायाः, मालविकायाः, कवितायाः, सुशीलायाः, शबानायाः, पत्रिकायाः, गंगायाः, शारदायाः, भारत्याः, भारत्याः वदन्तु। भारत्याः, नद्याः, लेखन्याः, राख्याः, राखी राख्याः, अङ्गन्याः, रामस्य, रामस्य। बहु समीचीनम्। रामः दशरथस्य पुत्रः। रामः कस्य पुत्रः? रामः दशरथस्य पुत्रः। कृष्णः वसुदेवस्य पुत्रः। कृष्णः कस्य पुत्रः? कृष्णः वसुदेवस्य पुत्रः। रामः सीतायाः पतिः। रामः कस्याः पतिः? रामः सीतायाः पतिः। लक्ष्मणः ऊर्मिलायाः पतिः। लक्ष्मणः कस्याः पतिः? लक्ष्मणः ऊर्मिलायाः पतिः। कृष्णः रुक्मिण्याः पतिः। कृष्णः कस्याः पतिः? कृष्णः रुक्मिण्याः पतिः। वसुदेवः देवकी। वसुदेवः कस्याः पतिः? वसुदेवः देवक्याः पतिः। उत्तमम्। दिल्ली भारतस्य राजधानी। दिल्ली कस्य राजधानी? दिल्ली भारतस्य राजधानी। लखनऊ कस्य राजधानी? लखनऊ उत्तर प्रदेशस्य राजधानी। बेंगळूरु कस्य राजधानी? बेंगळूरु कर्नाटकस्य राजधानी। बहु समीचीनम्। वाल्मीकिः रामायणस्य लेखकः। वाल्मीकिः कस्य लेखकः? वाल्मीकिः रामायणस्य लेखकः। व्यासः महाभारतस्य लेखकः। व्यासः कस्य लेखकः? व्यासः महाभारतस्य
उत्तमं। वयम् इदानीम् एकम् अभ्यासं कुर्मः। अहम् एकं कोष्टकं दर्शयामि, सर्वे अभ्यासं कुर्मः। दशरथः पुत्रः रामः, दशरथस्य पुत्रः रामः। वदन्तु। दशरथस्य पुत्रः रामः। उत्तमम्। शिवस्य पुत्रः गणेशः, वसुदेवस्य पुत्रः कृष्णः, रावणस्य पुत्रः मेघनादः, रामस्य पुत्रः लवः, धृतराष्ट्रस्य पुत्रः दुर्योधनः, अर्जुनस्य पुत्रः अभिमन्युः। रघुवंशस्य लेखकः कालिदासः। रघुवंशस्य लेखकः कालिदासः, रामायणस्य लेखकः वाल्मीकिः, महाभारतस्य लेखकः व्यासः, हर्षचरितस्य लेखकः बाणः, कर्णभारस्य लेखकः भासः। उत्तमम् उत्तमम्। सीतायाः पतिः रामः। वदन्तु। सीतायाः पतिः रामः, ऊर्मिलायाः पतिः लक्ष्मणः, सत्यभामायाः पतिः कृष्णः, पार्वत्याः पतिः शिवः, देवक्याः पतिः वसुदेवः, मंडोदर्याः पतिः रावणः, दमयन्त्याः पतिः नलः। यदि कोई शब्द अकारांत नहीं है तो हम उस शब्द के अंत में महोदय शब्द का प्रयोग कर सकते हैं। जैसे गांधी गांधी महोदयस्य, हिलरी हिलरी महोदयस्य, अब्दुल्ला अब्दुल्ला महोदयस्य। इसी प्रकार महिला के लिए महोदया शब्द जोड़ेंगे। जैसे रेणु रेणु महोदयायाः, अमीनबी अमीनबी महोदयायाः, मेरी मेरी महोदयायाः। महोदय के स्थान पर महाभाग, महाशय इत्यादि शब्दों का भी प्रयोग किया जा सकता है। जैसे गांधी गांधी महाभागस्य, हिलरी हिलरी महाभागस्य, रेणु रेणु महाभागायाः, अमीनबी अमीनबी महाभागायाः। वयम् अद्यापि एकस्य सुभाषितस्य अभ्यासं कुर्मः। भवन्तः इदानीं सुभाषितं शृण्वन्तु। अयं निजः परो वेति गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। अयं निजः परो वेति गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। वसुधैव कुटुम्बकम्। वसुधैव कुटुम्बकम्। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। लोके द्विविधाः जनाः भवन्ति। केचन
लघुमनस्काः ते चिन्तयन्ति एषः मम जनः, एषः मम जनः न इति चिन्तयन्ति। अन्ये केचन सन्ति महात्मानः उदारचरिताः, ते चिन्तयन्ति जगत् एव मम कुटुम्बः, लघुकुटुम्बः। तेषां दृष्ट्या समग्रः प्रपञ्चः एव मम कुटुम्बः। सज्जनाः एवं चिन्तनं कुर्वन्ति। यह अपना है या पराया है, ऐसा भेदभाव तो छोटे हृदय वाले लोग ही कर सकते हैं। उदार हृदय वाले लोग पूरे विश्व को एक छोटा परिवार समान ही मानते हैं। धन्यवादः।